द्वितीयोऽध्यायः। नारद उवाच वृथा खेदयसे बाले अहो चिन्तातुरा कथम् श्रीकृष्णचरणाम्भोजं स्मर दुःखं गमिष्यति। द्रौपदी च परित्राता येन कौरवकस्मलात् फालिता गोपसुन्दर्यः स कृष्णः क्वापि नो गतः। त्वं तु भक्तिः प्रिया तस्य सततं प्राणतोऽधिका। त्वया हूतस्तु भगवान् याति नीचगृहेष्वपि। सत्यादि त्रियुगे बोध वैराग्यौ मुक्तिसाधकौ कलौ तु केवला भक्तिर्ब्रह्म सायुज्यकारिणी। इति निश्चित्य चिद्रूपः सद्रूपां त्वां ससर्जः। परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभां बद्ध्वाञ्जलिं त्वया पृष्टं किं करोमीति चैकदा। त्वां तदाज्ञापयत कृष्णो मद्भक्तान् पोषयेति च। अङ्गीकृतं त्वया तद्वै प्रसन्नो भूद्हरिस्तदा। मुक्तिं दासीं ददौ तुभ्यं ज्ञानवैराग्यकाविमौ। पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च। भूमौ भक्तविपोषाय छायारूपं त्वया कृतं। मुक्तिं ज्ञानं विरक्तिं च सह कृत्वा गता भुवि। कृतादिद्वापरस्यान्तं महानन्देन संस्थिता। कलौ मुक्तिः चयं प्राप्ता पाखण्डावयपीडिता। तदाज्ञया गता शीघ्रं वैकुण्ठं पुनरेव सा। स्मृता त्वयापि चात्रैव मुक्तिरायाति याति च। पुत्रीकृत्य त्वयेमौ च पार्श्वे स्वस्यैव रक्षितौ। उपेक्षातः कलौ मन्दौ वृद्धौ जातौ सुतौ तव। तथापि चिन्तां मुञ्चत्वा मुपायं चिन्तयाम्यहं। कलिना सदृशः कोऽपि योगो नास्ति वरानने। तस्मिन् स्वां स्थापयिष्यामि गेहे गेहे जने जने। अन्यधर्मान् तिरस्कृत्य पुरस्कृत्य महोत्सवान्। तदा नाहं हरेदासो लोके त्वां न प्रवर्तये। तदन्विता स ये जीवा भविष्यन्ति कलाविह वापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरं। तेषां चित्ते वसदभक्तिः सर्वदा प्रेमरूपिणी। न ते पश्यन्ति कीनासं स्वप्नेऽप्यमलमूर्तयः। न प्रेतो न पिशाचो वा राक्षसो वा सुरोऽपि वा। भक्तियुक्तमनस्कानां स्पर्शनेन प्रभुर्भवेत्। न तपोभिर्न वेदैश्च न ज्ञानेनापि कर्मणा। हरिः साध्यते भक्त्या प्रमाणं तत्र गोपिकाः। नृणां जन्मसहस्रेण भक्तो प्रीतिर्हि जायते। कलो भक्तिः कलो भक्तिर्भक्त्या कृष्णः पुरः स्थितः। भक्तिद्रोहकराये च ते सीदन्ति जगत्त्रये। दुर्वासा दुःखमापन्नः पुरा भक्तविनिन्दकः। अलं व्रतैरलं तीर्थैरलं योगैरलं मखैः। अलं ज्ञानकथालापैः भक्तिरेकैव मुक्तिदा। सूत उवाच इति नारदनिर्णीतं स्वमाहात्म्यं निशम्य सा। सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत्। भक्तिरुवाच अहो नारद धन्योऽसि प्रीतिस्ते मयि निश्चला। न कदाचित् विमुञ्चामि चित्ते स्थास्यामि सर्वदा। कृपालुना त्वया साधो मदबाधाध्वंसिता क्षणात्। पुत्रयोस्ते तना नास्ति ततो बोधय बोधय। सूत उवाच तस्या वचः समाकर्ण्य कारुण्यं नारदो गतः। तयोर्बोधनमारेभे कराग्रेण विमर्दयन्। मुखं संयोज्य कर्णान्ते शब्दमुच्चैः समुच्चरन्। ज्ञानी प्रबुध्यतां शीघ्रं रे वैराग्य प्रबुध्यतां। वेद वेदान्तघोषैः सह
गीतापाठैः मुहुर्मुहुः बोध्यमानो ददातेन कथञ्चित्तोत्थितो बलात् नेत्रैरनवलोकन्तौ जृम्भन्तौ सालसावुहौ बकवत्पालितौ प्रायः शुष्ककाष्ठसमाङ्गकौ क्षुत्सामौ तौ निरीक्षैव पुनः स्वापपरायणौ ऋषिश्चिन्तापरो जातः किं विधेयं मयेति च अहो निद्रा कथं याति वृद्धत्वं च महत्तरं चिन्तयन् इति गोविन्दं स्मारयामास भार्गवः व्योमवाणी तदैवाभुन् मारिषे खिद्यतामिति उद्यमः सफलस्तेयं भविष्यति न संशयः एतदर्थं तु सत्कर्म सुरसेतुं समाचर तत्ते कर्माभिदास्यन्ति साधवः साधुभूषणाः सत्कर्मणि कृते तस्मिन् सनिद्रा वृद्धतानयोः गमिष्यति क्षणाद् भक्ति सर्वतः प्रसरिष्यति इत्याकाशवचः स्पष्टं तत्सर्वैरविविश्रुतं नारदो विस्मयं लेभे एदं ज्ञातमिति ब्रुवन् नारदोवाच अनयाकाशवाणिन्या गोप्यत्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेत्तयोः क्व भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं यदुक्तं व्योमभासया सूत उवाच तत्र द्वावपि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं तीर्थं विनिष्क्रम्य पृच्छन्मार्गे मुनीश्वरान् वृत्तान्तः श्रूयते सर्वैः किञ्चिन्निश्चित्य नोच्यते असाध्यं केचन प्रोचुर्दुर्गेयमिति सापरे मूकीभूतास्तथान्ये तु कियन्तस्तु पलायिताः हाहाकारो महानासीत् त्रैलोक्ये विस्मयावः वेदान्तघोषैश्च गीतापाठैः विबोधितम् भक्तिज्ञानविरागाणां नोदतिष्ठत्रिकं यदा उपायो न परोस्तीति कर्णे कर्णे च भञ्जनाः योगिना नारदेनापि स्वयं च ज्ञायते तु यत् तत्कथं शक्यते वक्तुमितरैरिह मानुषैः एवं ऋषिगणैः पृष्टैः निर्णयोक्तं दुरासदं ततश्चिन्तातुरः सोऽथ वदरीवनमागतः तपस्सरामि चात्रेति तदर्थं कृतनिश्चयः तावद्ददर्श पुरतः सनकादिन्मुनीश्वरान् कोटिसूर्यसमाभासा नुवाच मुनिसत्तमा नारद उवाच इदानीं भूरिभाग्येन भवद्भिः सङ्गमो भवत् कुमारा ब्रूवतां शीघ्रं कृपां कृत्वा ममोपरि भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः पञ्चहायन संयुक्ताः पूर्वेषाम् अपि पूर्वजाः सदा वैकुण्ठनिलयः हरिकीर्तनतत्पराः लीलामृतरसोन्मत्ताः अथा मात्रैकजीविनः हरिशरणमेवं हि नित्यं येषां मुखे वचः अतः कालसमादिष्टा जरायुष्मान्न बाधते येषां भ्रूभङ्गमात्रेण द्वारपालौ पहरे पुरा भूमौ निपयतो सद्यो यत्कृपातः पुरं गतौ अहो भाग्यस्य योगेन दर्शनं भवतामिह अनुग्रहस्तु कर्तव्यो मयि दीने दयापरैः अशरीरगिरोक्तं यत् तत्किं साधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरम् भक्तिज्ञानविरागाणां सुखमुत्पद्यते कथं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः कुमारा ऊचुः मा चिन्तां कुरु देवर्षे हर्षं चित्ते समावह उपायः सुखसाध्योऽत्र वर्तते पूर्व एव हि
अहो नारद धन्योऽसि विरक्तानां शिरोमणि सदा श्रीकृष्णदासानाम् अग्रणिर्योगभास्करः त्वयि चित्रं न मन्तव्यं भक्त्यर्थमनवर्तिनि घटते कृष्णदासस्य भक्तेः संस्थापना सदा ऋषिभिर्बहवो लोके पन्थानः प्रकटीकृताः श्रमसाध्यास्ते सर्वे प्रायः स्वर्गफलप्रदाः वैकुण्ठसाधकः पन्था सतो गोप्यो हि वर्तते तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते सत्कर्मा तव निर्दिष्टं व्योमभासा तु यत्पुरा तदुच्यते शृणुस्वाद्य स्थिरचित्तः प्रसन्नधि द्रव्ययज्ञस्तपो यज्ञा योगयज्ञस्तथा परे स्वाध्यायज्ञानयज्ञाश्च एतो कर्मविसूचकाः सत्कर्मसूचको नूनं ज्ञानयज्ञः स्मृतो बुधैः श्रीमद्भागवतालापः स तु गीतः सुखादिभिः भक्तिज्ञानविरागाणां तदोपसेण बलं महत् व्रजिष्यति द्वयोः कष्टं सुखं भक्तिर्भविष्यति प्रलयं हि गमिष्यन्ति श्रीमद्भागवतध्वनेः कलिर्दोषा इमे सर्वे सिंहशब्दाद्मृगा इव ज्ञानवैराग्यसंयुक्ता भक्तिः प्रेमरसावहा प्रतिगेहं प्रतिजनं ततः क्रीडां करिष्यति नारद उवाच वेदवेदान्तघोषैश्च गीतापाठैः प्रबोधितं भक्तिज्ञानविरागाणां नोदतिष्ठत्रिकं यदा श्रीमद्भागवतालापात् तत्कथं बोधमेष्यति तत्कथासु तु वेदार्थः श्लोके श्लोके पदे पदे छिन्नन्तु संशयं ह्येनं भवन्तो मोघदर्शनाः विलम्बो नात्र कर्तव्यः शरणागतवत्सलाः कुमारा ऊचुः वेदोपनिषदां सारात् जाता भागवती कथा अत्युत्तमा ततो भाति पृथक्भूता फलाकृतिः आमूलाग्रं रसन्तिष्ठन् नास्तेन स्वाद्यते यथा स भूय सम्पृथक्भूत फले विश्वमनोहरः यथा दुग्धे स्थितं सर्वैर्न स्वादायोपकल्पते पृथक्भूतं हि तद्गव्यं देवानां रसवर्धनम् इक्षूणामपि मध्यान्तं शर्करा व्याप्य तिष्ठति पृथक्भूता च सा मिष्टा तथा भागवती कथा इदं भागवतं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितं वेदवेदान्तसुस्नाते गीताया अभिकर्तरि परितापवती व्यासे मुह्यन्त्यज्ञानसागरे तदा त्वया पुरा प्रोक्तं चतुःश्लोकसमन्वितं तदीयश्रवणात् सद्यो निर्बाधो बादरायणः तत्र ते विस्मयः केन यतः प्रश्नकरो भवान् श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशनं नारद उवाच यद्दर्शनं च विनिहन्त्यशोभानि सद्यः श्रेयस्तनोति भवदुःखदवार्धितानां निःशेषशेषमुखगीतकथैकमाना प्रेमा प्रकाशकृतये शरणं गतोऽस्मि भाग्योदयेन बहुजन्म समार्जितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोहमदान्धकार नासंविधाय हि ततोदयते विवेकः। जय जयति श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये
कुमार नारद संवादो नाम द्वितीयोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्री कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे नाथ नारायण वासुदेव, हे नाथ नारायण वासुदेव, हे नाथ नारायण वासुदेव, हे नाथ नारायण वासुदेव, हे लक्ष्मी नारायण वासुदेव, हे लक्ष्मी नारायण वासुदेव,